पाकयज्ञम् वा अन्वाहिताग्नेः पशव उपतिष्ठम् द्वविदा खलु वै पाकयज्ञस्यैषाम् त्वराप्नुयाजानो राजानि यजमानस्य लोके महिताता वा श्रियमाणामभिमम् रजयतसुरोपवर्षवर्णदेहीति पशवो वा यदा पशूनेवो बह्वजते यजुजम् वै देवा अदुग्रनियज्ञोऽसुरागुम् अदुहत्ये सुरा यज्ञदुग्धाः पराभवनयो वै यज्ञश्च दोहम् विद्वान् यजते यज्ञम् यजमानम् दुहे सा मे सत्याशीरस्य यज्ञश्च भूयादित्या हैष वै यज्ञस्य दोहस्ते नैवैनम् दुहे प्रत्ता वै गौर्दुहे प्रत्येडा यजमानाय दुह एते वायुडायैस्तनायुडोपहूतेति वायुर्वत्सोरिहोरेणामुपह्वजे ततरिहि यजमानो होदारमीक्षमाणो वायुम् मनसाध्याये मात्रे वत्समुपापसृजति सर्वेण वै यज्ञे देवास्वर्गम् लोकमाजन् पाकयज्ञेन अनुरश्राम् यत्सेनामनमुपावर्तताम् देवासुरा व्यह्वयन्त प्रतीचीम् देवाः पराजयमसुराः सा देवानुपावर्तत पशवो वैरदेवानवृणत पशवो सुरा न जुहुर्यम् कामजेता पशुस्यादिति पराजेन्दस्येडामुपह्वजेता पशुदेवालिजम् कामजेत पशुमान् सादिति प्रतीचेन्दस्येडामुप ह्वजेत पशुमाने भवति ब्रह्मवादिनो वदन्ति सत्त्वारिडामुपह्मजेतजुडामुबहूयात्मानविडायामुपह्मजेतेति सा नः प्रजा सुप्रतोर्तिर्मघो नीत्याहेडामेवो बहूयात्मानमिडायामुपह्मजतेभ्यस्तमिव बाले तद्यज्ञस्य यदिडा सामि प्राश्नन्ति सामि मार्दयम् ददेत प्रतिवा असुराणाम् यज्ञो यच्छद्यत ब्रह्मणा देवा समदधर्बृहस्पतिस्तनुतामिमन्नयज्ञाः ब्रह्म वै देवानाम् बृहस्पतिर्ब्रह्मणैव यज्ञकम् सन्दधाति मिच्छन्नै यज्ञकम् समिमम् दधात्विद्याह सन्तत्यै विश्वे देवादिहमादयन्तामित्याह सन्तत्यैव यज्ञम् देवेभ्यो निदिशदियाम् वै यज्ञे दक्षिणाम् ददाति तामश्च पशवो नुसङ्ग्रामम् दिशदेशदे धाना पशुर्भावको यजमानेन खलु वै तत्कार्यमित्या यथा देवत्रा दत्तम् कुर्वेदात्मन् पशून् रमदेते ब्रह्मबिन्बस्वेद्याह यज्ञो वै ब्रह्मो यज्ञमेव तम् महयत्यथो देवत्रैव दत्तम् कुरुत आत्मन् पशून् रमजते न ततो मे माक्षायेत्याहाक्षितिमेवोपैति कुर्वतो मे मोपदसदित्याह भूमानमेवोपैति सर्गश्रवाः सौवर्चनसस्तुमिञ्जमोपोदितिमुवाचयत्सत्रिणा गुह्मोदाभोः कामिडामुपाह्वसादिदामुपाह्वयिति होवाचया प्राणेन देवान्दाधारव्यानेन मनुष्यानपानेन विरेणिति छिनत्ति सा न छिनत्ति इति शनत्येति होवाच शरीरम् वा अस्येतदुपा आह्वथायिति होवाच गौर्वा अस्ति शरीरम् याम् वावतौ तत्पर्यवदताय्या यज्ञे देयते सा प्राणेन देवान्दाधारया मनुष्या जीवन् दिशा जानेन मनुष्याणेयाम् पितृभ्यो घृतम् दिशा पानेन पित्रे निज देवम् मेद पशुमान् भवत्यथ वैतामुपाह्व इति होवाचया प्रजाः प्रभव प्रत्या भवतेत्यन्नम् वा अस्येतदु वा आह्वसादिहो वाचौषधजो वा अस्या अन्नमौषधजो वै प्रजाः प्रभवम् ते प्रत्या भवन्ति च देवम् वेदान्नादो भवत्यथ वेदामुपाह्विहो वाचया प्रजाः परा भवन्तेरनु गृह्णादि प्रत्या भवन्तेर्गृह्णादेति प्रतिष्ठाम् वा अस्येतदु वा आह्वसादिहो वाचेदम् वा अस्ये प्रतिष्ठेदम् वै प्रजाः परा भवन्तेरनुगृह्णादि प्रत्या भवन्तेर्गृह्णादि यदेवम् वेद प्रत्येव तिष्ठत्यथ वेदामुपाह्व इति होवाचयस्ये विक्रमणे घृतम् प्रजाः सन्देवम् देः पिबन्तेति छिनत्ति सा न छिनत्ति इति न छिनत्येति होवाच प्रतुजनयतेत्येषपालिडामुपाह्वथा इति होवाच वृष्टिर्वालिडा वृष्ट्यै वै निक्रमणे घृतम् प्रजाः सञ्जीवम् ते पिबन्ति च एवम् वेद प्रैव जायतेन्नादो भवति
परोक्षं वा अन्ये देवा युज्यन्ते प्रत्यक्षमन्ये यद्यजते यदेव देवाः परोक्षमिज्यन्ते तानेव तद्यजति यदन्वाहारिजमाहरत्ये देवै देवाः प्रत्यक्षं यद्ब्राह्मणास्तानेव तेन प्रेणात्यथो दक्षिणैवासेषासो यज्ञस्यैव छिद्रमपि दधाति यद्वै यज्ञस्य क्रोरै यद्विलिष्टं तदन्वाहार्येणान्वाहरज तदन्वाहार यस्यान्वाहार्यत्वं देवदूता बाध्यते यदृत्विजोलिलं वाहार्यमाहरति देवदूता नैव प्रीणादेवेभ्यो यज्ञान् व्याधि सत्सरिणि जानो मन्यत स देतमन्वाहारिजमभक्तमवश्यत्तमात्मन्न धत्त स वा देश प्राजापत्यो यदं वाहार्योजस्येवं विदुषोऽन्वाहार्य आश्रियते साक्षादेव प्रजापतिमिधात्यपरिमितो निरुप्यो परिमितः प्रजापतिः प्रजापतेरात्ते देवा वेयद्यज्ञे कुर्वदसुरा अकुर्वदते देवादेतं प्राजापत्यमन्वाहार्यमवश्यन्तमन्वाहरन्त ततो देवा अभवन्परासुराजस्यैवं विदुषोऽन्वाहार्याह्रियते भवत्यात्मना परास्य भ्रातृविजो भवति यज्ञेन वादिष्टि पक्वेण पूर्तिरस्यैवं विदुषोऽन्वाहार्य आश्रियते सत्त्वे वेष्टा पूर्ते प्रजापतेर्भागोऽसीत्याह प्रजापतिमेव भागधेलेन समर्थयत्योर्जस्वान्पयस्वानित्याहोर्जमेवास्मिन् भजो दधाति प्राणापानौ मे बाहि समानौ जानौ मे बाहेत्याहाशमेवैतामाशास्ते क्षितोऽस्ते क्षित्ये त्वा मामे क्षेष्ठामुत्रामुष्मिल्लोकयुद्याह क्षेगते वा अमुष्मिल्लोकेन्न मितः प्रदानज्ञमुष्मिल्लोके प्रजा उपजीवन्ति च देवमभिमृषत्यक्षतिमेवेन गमयति नास्यामुष्मिल्लोकेन्न क्षीयते बलेशोऽहं देवगज्जजाः प्रजावाहान् भोजा समित्याः बलेशा वै प्रजापतिः प्रजा असृजते नैव प्रजा सृजते न राशकं तस्याहं देवगज्जजा पशुमान् भोजा समित्याः न राशकं सेन वै प्रजापतिः पशो न सृजते नैव सृष्टकृतोऽहं देवयज्जलायुष्मान् यज्ञेन प्रतिष्ठाङ्गमेदमित्याहायुदेवात्मं धत्ते प्रतिजज्ञेन तिष्ठलिदर्शवोर्णमासयोर्वै देवाच्छति मनोदजं दर्शवोर्णमासाभ्यामसुरानपानुदन्दाग्नेरहमुज्यति मनोञ्जेषमित्याह दर्शवोर्णमासयोरेव देवतानाङ्गजमानमुज्यति मनोज्जगत दर्शवोर्णमासाभ्यां भ्रातुर्यानपनुत देवाचपतेभ्यां यो हत्यन्नं वैवाजोऽन्नमेवावरुन्धे द्वाभ्यां प्रतिष्ठत्ये यो वै यज्ञस्य द्वौ दोहौ विद्वान् यजत उभजत एव यज्ञं दुहे पुरस्ताच्चोपरिष्टाच्चैष वा अन्यो यज्ञस्य दोहगिरायामन्यो जरिहि होता इदमानस्य नाम गृह्णीजात्तरिः रोजादेमा अग्मन्नाशुषो दोहकामा इति सद्वस्तुता एव देवता दुहेऽथो भजत एव यज्ञं दुहे पुरस्ताच्चोपरिष्टाच्चरोहितेनत्वाग्निर्देवता ङ्गमयत्वित्याहैते वै देवाश्वा यजमानः प्रस्तरो यदेते प्रस्तरं प्रहरति देवाश्वै देव यजमानगं सुवर्गं लोकं गमयति विदेवं चाविरसनाविरश्मेरित्याहैष वा अग्नेर्विमोकस्तेनैवैनं विमुञ्चति विष्णोः संयोरहं देव यज्ञेन प्रतिष्ठाङ्गमेदमित्याह यज्ञो वै विष्णुर्यज्ञदेवान् ततः प्रतिष्ठति सोमस्य अहं देव यज्ञदासुरेतारेतोषीदेव्याः सो नो वैदेतोधास्येणैव रेत आत्मं धत्ते त्वष्टुरहं देव यज्ञजा पशूनागं रूपं पुषेदमित्याह त्वष्टा वै पशूनां विसुनानागं रूपकृत्तेनैव पशूनागं रूपमात्मं धत्ते
देवानां पत्नीरग्निर्गृहपतिर्यज्ञस्तमिशनं तजोरहं देव यज्जयामिशनेन प्रभूजासमित्याहैतस्माद्वै मिथुनात् प्रजापतिर्मिथुनेन प्राजायतस्मादेव यजमानो मिथुनेन प्रजादते वेदोऽसि वित्तिरसि विदेदेत्याह वेदेन वै देवा असुराणां वित्तं वेद्यमविन्दं तद्वेदस्य वेद यद्यद्भ्रातृजस्याभिध्याये तस्य नाम गृह्णीजात्तदेवास्त्र सर्वं वृन्दे हृदवन्दं कुलाजिनगं राजस्पोषकं सहस्रिणं वेदो ददातु वाजिनमित्याह प्रसहस्रं पशूनाः प्राज्ञास्य प्रजायां वाजे जागते जगेवं वेद ध्रुवां वेक्ष्यमानाय यज्ञो निरक्ष्यते यज्ञं यजमानो यजमानं प्रजा ध्रुवामाप्याजमानाय यज्ञान् वाप्याजते यज्ञं यजमानो यजमानं प्रजा आप्याजतां ध्रुवाघते नेत्याह ध्रुवामेवाप्याजयति कामाप्याजमानाय यज्ञान् वाप्याजते यज्ञं यजमानो यजमानं प्रजा प्रजापतेर्भान्नाम लोकस्तस्मिज्ञस्त्वा धामि सह यजमानेत्याहायं वै प्रजापतेर्विधान्नाम लोकस्तस्मिन्ने वैनं दधाति सह यजमाने नरिष्यलि भवाने तद्यद्यजते यद्यजमानभागं राज्ञात्यात्मानमेव प्रीणात्येतावान् वै यज्ञो यावान् यजमानभागो यज्ञो यजमानो यद्यजमानभागं राज्ञाति यज्ञदेव यज्ञं प्रतिष्ठापयत्येतद्वै सूर्यवसगं ोदकैयद्बलिश्चापश्चेतं यजमानस्यायतनैयद्वेदिर्यत्पूर्णपात्रमन्तर्वेदि न यदिष्वदेवायतने सूर्यवसगं सोदकं कुरुते सदसि सन्मे भोजायत्याहापो वै यज्ञ आपोमृतं यज्ञमेवामृतमात्मन् धत्ते सर्वाणि वै भूतानि मृतमुभयं दमनोभयं दिप्राच्यां दिशि देवारित्विजो मार्जयन्दामित्याहेश वै दर्शपूर्ण मासजोरवभृशोजान्येवैनं भूतानि मृतमुभयं दमनोभयं दितैरेव सहापभृशमवैति विष्णुमुखा वै देवाश्छन्दोभिरिमां लोकाननपदेयमभ्यजनयद्विष्णुक्रमान् क्रमते विष्णुरेव भूत्वा यजमानश्छन्दोभिरिमां लोकाननपदेयमभिजयति विष्णोः क्रमास्तभिमादिहेत्याह गायत्रे वै पृथिवीभ्रेष्टभवन्दरिक्षं जागते ौरानुष्टुभिर्दिशन्दोभिरेवैमान् लोकानि यथा पूर्वमभिजगति अगन्मसुभस्वनगन्मेद्याः सुवर्गमेव लोकमेति सन्दिशस्ते माच्छित्स्यते नमस्तस्मै देवा वृक्षेद्याः दशा ऋजुरेवैतत्सुभोरसि श्रेष्ठो रश्मीनामायुद्धा अस्याजुर्मेधेद्याः शिषमेवैतामाशास्ते प्रवादेशोऽस्माल्लोकाच्च वदे द्रो विष्णुक्रमान् क्रमदे सुवर्गाय हि लोकाय विष्णुक्रमाः क्रम्यन्ते ब्रह्मवादिनो वदन्ति सत्त्वै विष्णुक्रमान् क्रमेण यजमान् लोकान् भ्रातृव्यस्य संविद्य पुनरिमं लोकं प्रत्यवरोहेदित्येष वा अस्य लोकस्य प्रत्यवरोहो यदाहेदमहममुं भ्रातृव्यमाभ्यो दिग्भ्योऽस्यैधिभजतेमानेव लोकान् भ्रातृव्यस्य संविद्य पुनरिमं लोकं प्रत्यवरोहति संज्योतिषा भोगमित्याहास्मिन्नेव लोके प्रतिदिग्ध ृतमन्वावर्तयत्याहासौ वा आदित्ययन्द्रस्तस्यैवावृतमनुपर्यावर्तते दक्षिणापर्यावर्तते स्वमेव वीर्यमनुपर्यावर्तते तस्माद्दक्षिणार्ध आत्मनो वीर्यावर्तरोधो आदित्यस्यैवावृतमनुपर्यावर्तते समहं वृजया संमया वृजयत्याहाशिषमेवैतामाशास्ते समिद्धो अग्ने मे देदिहि समे अग्ने देव्या समित्याह यथा ऋजुरेवैतद्वसुमान् यज्ञोपसेजान् भोजा समित्याहाशिषमेवैतामाशास्ते बहु वैगार्हपत्यस्यान्ते विश्रमिव चर्यत आग्निपावमानेभ्यां गार्हपत्यमुपतिष्ठत् पुनात्येवाग्निं पुनीत आत्मानन्दाभ्यां प्रतिष्ठत्या अग्ने गृहपदयित्याह यथा ऋजुरेव
वैतच्छतगम् हि वारित्याह शतम् वाहेमन्तानिन्द्रिते दे दिवा वैतदाह पुत्रस्य नाम गृह्णात्यन्नादमे वैनम् करोति तामाशिषमाशासेतम्ब्रोजाद्यस्य पुत्रो जातस्यात्तेजस्येवास्य ब्रह्मवर्तसि पुत्रो जायते तामाशिषमाशासे मुष्णे ज्योतिष्मदेमिति ब्रूजाद्यस्य पुत्रो जातस्यात्तेज एवास्मिन् ब्रह्मवर्चसं दधाति यो वै यज्ञं प्रयुज्यन विमुञ्चत्य प्रतिष्ठानो वै स भवति कस्त्वाजनकृसत्त्वा विमुञ्चत्यत्याह प्रजापतिर्मैकः प्रजापतिनैवैनं युनक्ति प्रजापतिना विमुञ्चति प्रतिष्ठित्यायेश्वरं वै व्रतमविसृक्तं व्रतोऽग्ने व्रतबले व्रतमचारुषमित्याह व्रतमेव विसृजते शान्त्या अप्रदाः जपराय वावयज्ञे दिननि वर्तते पुनर्यो वै यज्ञस्य पुनरालम्भम् विद्वान् यजते तमभिनिवर्तते यज्ञापभोवस आपभोवेत्याहैष वै यज्ञस्य पुनरालम्भस्तेनैवैनम् पुनरालभतेन वरुद्ध्या वारेतस्य विराज्याहिराज्ञः सन्न सभः पशवः खलु वै ब्राह्मणस्य सभेष्वा प्रानुक्रम्य ब्रूयाद्गोमागम् अग्ने विभागम् अश्वे यज्ञयत्यव सभागम् रुन्धे प्रसहस्रम् पशूनाः प्रोत्यास्य प्रजायाम् वाजे जायते देवसमितः प्रसुपयज्ञम् प्रसुपयज्ञपतिम् भगाय दिव्योगन्धर्वः केतपोः केतन्नः पुनाद वाचस्पतिर्वाच मध्यस्पदादिनः इन्द्रः समज्रो शिवार्त्रघ्नस्त्वजाजम् रुद्रम् बद्धात् वाजस्य न प्रसवे मातरम् महेमदितिर्नामवचसागरामहे यस्यामिदम् विश्वम् भुवनमाविवेशतस्यान्नो देवस्य विदा धर्म साविशत् अप्स्वन्तरमृतमप्सुभेदजमवामुत प्रशस्तिश्वश्वाभवसवादिनः वायुर्वा त्वा मनुर्वा त्वा गन्धर्वाः सप्तविगुंसतिः ते अग्रे अश्वमायुञ्जम् ते अस्मिन् जपमादधुः अपान्नपादाशुहे मनुजवोर्म्यः ककुद्मान्वतोर्दर्वादसादमस्तेनायम्बाजगुंसे विष्णाक्रमाद विष्णाः क्रान्तमसि विष्णोर्विक्रान्तमस्यङ्कोऽन्यङ्काभिदोरसंज्ञोध्वान्तम् वादाग्रमनुसञ्चरम् द्वौ दूरे हेतेन्द्रिया वाहान्पदप्रीतेनाग्नजः पप्रजः पारयन्तु देवस्याहकम् सवितुः प्रसवे बृहस्पतिना वाचचितावाचम् जेषम् देवस्याहकम् सवितुः प्रसवे बृहस्पतिना वाचचिता बर्हिर्ठन्नाककम् रुहेदमिन्द्राय वाचम् वदतेन्द्रम् वाचम् चापयतेन्द्रो वाचमजयत् अश्वाजनि वाचनि वाजेषु वाजिने वत्यश्वाहान् समत्सु वाजय अनुराधिसप्तिरसि वाद्यसि वाजिनवाजम् धावत मरुताम् प्रसवेदयतभियोजनामिमेभ्रमध्वनस्कभ्रेदकाष्ठाङ्गच्छत वाजय वाजयवत वाजिनो नो धनेद विप्रा अमृतारतज्ञाः अस्य मध्वः पिबतमादयद्धम् दृप्ता जातपथिमद्देव जाने तेनो अर्वन्तो हवनश्रुतो हवम् विश्वे शृण्वन्तु वाजिनः मिथद्रवः सहस्रसा मेधसा दासनिष्यमः महोरे रत्नकौ समिषेषजभृडे शन्नो भवन्तु वाजिनो हवेषु देवदाता मिथद्रवः स्वर्गाः जम्भयन्तो हिमृकटुम् रक्षाकम् शिसने यस्मद्युजमन्नमेवाः एषस्य वाजे क्षिमणिम् तुरण्यति ग्रीवायाम् बद्धो अपि कक्ष आसने कृतम् दधिग्रा अनुसन्तवेः त्वत्पथामम् काव्यस्यन्वापने भणत् तस्मास्य द्रवतस्तुरण्यतः पर्णन्नवेरनुवादिप्रगन्धिनः शेनस्य भद्रजतो अङ्गसंवरिदधिग्राविण्णः सहोर्जातरित्रतः आमावाजस्य प्रसवोदकम् ज्ञादाद्या वा पृथिवी विश्वशम्भो आमागन्ताम् विदरा मातरा च मा सोमो अमृतत्वाय गम्यात्
वाजिनो वाजजितो वाजकम् सरिष्यन्तो वाजञ्जेष्यन्तो बृहस्पतेर्भागमवजिघ्रत वाजिनो वाजजितो वाजकम् ससृवागम् सो वाजञ्जिगिवागम् सो बृहस्पतेर्भागेन ब्रह्ममियम् वस्सा सत्या सन्धा भोद्यामिन्द्रेण समधध्वमजेजिपतमनस्पतदजिन्द्रम् वाजम् विमुच्यध्वम् क्षत्रस्योर्गमसि क्षत्रस्य यो निरसि जायये सुवोरोहावरोहावहि सुवर्हन्नाभुभयो सुवोरोक्ष्यामि वाजश्च प्रसवश्चाभिजश्च क्रतुश्च सुभश्च भोर्ध्याचव्यस्नेयश्चान्त्यागनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् जानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पतागुम् सुपद्देवागुम् अगन्मामृता अभोम प्रजापतेः प्रजा अभोम समहम् प्रजया सम्मजा प्रजा समहगम् राजस्पोषेण सम्मजा राजस्पोषोन्नाजत्वान्नाद्याजत्वा वाजाजत्वा वाजजित्यादेः कामृतमसि पुष्ट्यरसि प्रजननमसि वाजस्येमम् प्रसवः सुषुभे अग्रे सोमगम् राजा नमोषधे स्वप्सु अस्मभ्यम् मधुमतेर्भवन्तु वजगम् राष्ट्रे दाग्रजाम पुरोहिताः राजस्येदम् रसव आबभूवे माच विश्वा भुवनानि सर्वतः सरिराजम् पर्ये च प्रजानन् प्रजाम् पुष्टिम् वर्धयमानो अस्मे माजस्ये माम् प्रसव शिश्रुजे दिवमिमाच विश्वा भुवनानि सम्राट् अलित्सन्दम् दापयतु प्रजानन् रगञ्चनः सर्ववीराङ्गच्छतु अग्ने अक्षावदेह नः प्रतिनः सुमना भव प्रणायच्छ भुवस्पदेह नग असि नस्त्वम् प्रणायच्छ त्वर्यमा प्रभगः प्रबृहस्पतिः प्रदेवाः प्रोदसो नृता प्रवाग्देवी ददातु नः हर्यमणम् बृहस्पतिमिन्द्रम् दानाय चोदय वाचम् विष्णुगुम् सरस्वतीगुम् सविदारम् च वाजिनम् सोमगुम् राजानम् वरुणमग्निमम् बालभामहे आदित्यान् विष्णुगुम् सूर्यम् ब्रह्माणम् च बृहस्पतिम् देवस्य द्वासविदुः प्रसवेश्विनाः बाहुभ्याम् वोष्णो हस्ताभ्यागुम् सरस्वत्ये वाचोऽयम् दुर्यन्त्रेणाग्नेस्त्वासाम्राज्येनाभिषिञ्चामेन्द्रस्य बृहस्पतेस्त्वासाम्राज्येनाभिषिञ्चामि अग्निरेकाः अक्षरेण वाचमुदजयदश्विनोऽक्षरेण प्राणापाणामुदजयताम् विष्णुस्त्र्यक्षरेण लोकानुदजयत्सोमश्चतुरक्षरेण चतुष्पदः पशोनुदजयत्पूषा पञ्चाः अक्षरेण पङ्क्तिमुदजयद्धाताषडक्षरेण रणतोऽनुदजयन् मरुतः सप्ताक्षरेण सप्तपदागुं शक्वरीमुदजयम् बृहस्पतिरक्षाक्षरेण गायत्रेण विद्रोणवा क्षरेण त्रिमुदग्स्तोममुदजद्वरुणोदशाक्षरेण विराजमुदजदिन्द्रजेकादशाक्षरेण त्रिष्टुभमुदजद्विश्वे देवान्द्वादशाक्षरेण जगति मुदजजन्मसमस्त्रयोदशाक्षरेण त्रयोदशग्स्तोममुदजयन् रुद्राश्चतुर्दशाक्षरेण चतुर्दशग्स्तोममुदजयन्नादित्याः पञ्चदशाक्षरेण पञ्चदशग्स्तोममुदजयन्नदिषोडशाक्षरेण षोडशग्यस्तोममुदजगत् प्रजापतिः सप्तदशाक्षरेण सप्तदशग्यस्तोममुदजगत् उपनामभिषेदोऽसि नृषदम् त्वा दृषदम् भुवन सदमिन्द्राय दुष्टम् गृह्णाम् नेषतेजोनिरिन्द्राय त्वोपजामभिषेदोऽस्य सुषदम् ताक्षत सदम् व्योम सदमिन्द्राय दुष्टम् गृह्णाम् नेषतेजोनिरिन्द्राय त्वोपजामगृहेदोऽसि पृथिविषदम् त्वान्तरिक्षसदम् नाकसदमिन्द्राय दुष्टम् गृह्णाम् नेषतेजोनिरिन्द्राय त्वा ये ग्रहाः पञ्चजनेनादेशाः तिस्रः परमजाः नैर्यः कोशः समुज्जितः
तेषाम् विषप्रियाणामिषमोर्जघम् समग्रभीमेषतेजोनिरिन्द्रायत्वा अपाकम् रसमुद्वयसघम् सूर्यरश्मिकम् समाभृतम् अपाकम् रसस्य जो रसस्तम्बो गृह्णाम्युक्तममेषतेजोनिरिन्द्रायत्वा अयाविष्ठाजनजम् गर्वराणि सहि धृणिरुरुर्वराजगातुः स प्रच्युदैः धरुणो मध्वो अग्रग्रस्वायाञ्जप्तनुवाहाम् तनोमैरयत उपयामगृहेतोऽसि प्रजापतये त्वा दुष्टम् गृह्णाम् नेषतेजोनिः प्रजापतये त्वा अन्वहमासा अन्विद्वतान्यन्वोषधीरनुपर्वतासः अन्विन्द्रगुम् रोदसी वावशाने अन्वापो अजिहत जायमानम् अनुतेदानि महरिन्द्रियाय सत्राते विश्वमनुवृद्रहत्ये अनुक्षप्रमनसः रजप्रेन्द्रदेवेभिरनुते दृढह्ये इन्द्राणि मासुनारिषसुपत्ने महमश्रवम् न ह्यस्या अपरम् च न जलसामरदेपतिः नाहमिन्द्राणि रारणसक्षुर्मृषाकपेरिते यस्येदमप्यगम् हविः प्रियम् देवेषु गच्छति योजातदेव प्रथमो मनस्वान् देवो देवान् क्रतुमावृजभूषत् यस्य सुष्माद्योजसे अभ्यसेतान् ब्रह्मस्य मह्नास जनासलिङ्गः आदमहलिन्द्रोच्युग्रसमन्यभो यत्समरम् तसेनाः पथाविद्युन्नर्यस्य बाहुवोर्माते मनो विश्वद्रियग्विचारीत् मानो मध्येनाभरारद्धिरन्नः प्रदाशुषे दातवे भूरियत्ते नव्ये देष्णे शस्ते अस्मिन्दमुक्षे प्रब्रवामवयमिन्द्रस्तुवन्तः आतु भरमागिले तत्परिष्ठाद्विद्माहि त्वा वसुपतिम् वसूनाम् इन्द्रयत्ते माहिनम् तत्रमस्त्यस्मभ्यम् दद्धर्यश्व प्रजन्धि प्रदातारकम् हवामह इन्द्रमाहविषा वयम् उभाहिहस्ता वसुना वृणस्वा प्रयच्छ दक्षिणादोदसव्यात् प्रदाता वज्रे वृषभस्तु राशात् सुष्मे राजा विग्रहा सोमपावा अस्मे यज्ञे बर्हिष्या निषद्याथाभवजमानाय संयोः इन्द्रः सुत्रामा स्वभागुम् अवोभिः सुमृडेको भवतु विश्ववेदाः बाधताम् देशोभयम् कृणोतु सुवीर्यस्य पदयस्याम तस्य भजगम् सुमतौ यज्ञयस्यापि भद्रे सौ मनसे स्याम स सुत्रामा स्वभागुम् इन्द्रो अस्मे आराच्चिद्वेषस्तनुतर्युजोतु देवदेर्नः स धमाद इन्द्रे सन्तु दुविवाजाः क्ष्वन्तो याभिर्मदे मा प्रोऽश्वस्मै पुरोरथमिन्द्राय शोषमर्चत अभीकेचिदुलोककृत्सङ्गे समत्सुमित्रहा अस्माकम् बोधिचोदिता न भन्तामन्यकेशा ज्यागा अधिकन्वसु अनुमत्ये पुरोडाशमष्टाकपादन्नर्वपदिधे दुर्दक्षिणाये प्रत्यञ्च संज्ञाया अवशेयन्ते तन्नैरृतमेककपालम् कृष्णम् वासः कृष्णतोषम् दक्षिणावेः स्वाहाहुदिञ्जुषाणदेशते निरृते भागो भूते हविष्मत्यसि मुञ्चे मम गुम्हस स्वाहा नमो यजितम् चकारादित्यम् चुरन्नर्वपदि वरो दक्षिणाग्नावैष्णवमेकादशकपालम् वामनो दक्षिणाग्नेशोमेदमेकादशकपालगुम् हिरण्यम् दक्षिण इन्द्रमेकादशकपालवृषभो वहे दक्षिणाग्नमष्टाकपालमहेन्द्रम् दधृषभो वहे दक्षिण इन्द्राग्नम् द्वादशकपालम् वैश्वदेवम् चरुम् रथमजो वत्सो दक्षिणा सौम्यज्ञश्यामाकम् चरुम् वासो दक्षिणा सरस्वत्ये चरुम् सरस्वते चरुम् विथनौ गावो दक्षिणा ष्टाकपालम् निर्वपदि सौम्यम् चरुगुम् सावित्रम् द्वादशकपालगुम् सारस्वतम् चरुम् वौष्णम् चरुम् मारुतगुम् सप्तकपालम् वैश्वदेवे मामिक्षाम् द्यावामिचिन्द्रमेककपालम् ऐन्द्राग्नमेकादशकपालम् मारुते मामिक्षाम् वारुणे मामिक्षाम् कायमेककपालम् ब्रहास्यानिर्हवामहे मरुतो यज्ञवाहसः करम्भेण सजोषसः मोषो न
इन्द्रवृत्सुदेवास्तस्मदे सुष्मिन्नवया महेश्यस्य मेधुषो यव्या हविष्मतो मरुतो वन्दते गीः यद्ग्रामेदरण्ये यत्सभाया यदिन्द्रिये यदक्षोद्रे यदर्जयेनश्च कर्मा भयम् यदेकस्याधि धर्मणि तस्या भजत नमसि स्वाहा अग्रम् कर्म कर्म कृतः सह वाचामयो भुवा देवेभ्यः कर्म कृत्वा स्तम्भयत सुदानवः अग्नयेनेकपदे पुरोडाशमष्टाकपादम् निर्मपदि साकगुं सोल्लेहाद्यदा मरुद्भः सान्दवनेभ्यो मध्यन्ति ने चरुम् मरुद्भ्यो गृहमेधिभ्यः सर्वासाम् दुग्धे सालिम् चरुम् पूर्णादर्विपरापदसुपोर्णा पुनरापदा वस्ने भविक्रेणावहाजहमोर्जगुंशतक्रतो देहि मे ददामि ते निमेधेहि निते दधे निहारमिन्निमेहरा निहारन्निहरामि ते मरुद्भ्यः क्रीडिभ्यः पुरोडाशगुं सप्तकपालन्निर्वपदि साकगुं सूर्यमाद्यधाग्नेयमष्टाकपालम् निर्वपदि सौम्यम् चरुगुं सावित्रम् द्वादशकपालगुं सारस्वतम् चरुम् पौष्टम् चरुमैन्द्राग्नमेकादशकपालमैन्द्रम् चरुम् वैश्वकर्मणमेककपालम् सोमार्यमिद्रमदे पुरोडाशगुं षट्कपालम् निर्वपदि पितृभ्यो बलिषद्भ्यो धानाद्विदृभ्योग्रेष्वात्तेभ्योऽभिपान्यादि दुग्धे मन्थमे दत्ते ततये चत्वामम् ये दत्ते पितामह प्रपितामहजे चत्वामन्मत्रपितलो यथा भागम् मन्दध्वगुं सुसन्दृशम् वा वयम् मघवन्मन्दि श्रीमहि कृणोऽनम् पूर्णबन्धुरस्तुतो यासि वशागुम् अनु यो जान्मिन्द्रते हरि अक्षन्नमे मदन्तह्यवप्रिया अधोषत हस्तोषतस्वभानवो विप्राणविष्ठजामति यो जान्मिन्द्रते हरि अक्षम् पितरो मे मदन्त पितरोति कृपन्त पितरो मे वृजन्त पितरः परेदमितरः सोऽन्यागम्भीरैः पृथिभिः पूर्वजैः अथाभिदयम् सुविदत्रागुम् अपि तजमे नये सधमादम् वदन्ति मनोन्बाहुवामहे नाराशगुंसेन स्तोमेन मृणाञ्चमन्मभिः आनयेतु मनः पुनः क्रत्वे दक्षागजीवसे ज्योक्ष सूर्यम् दिशे पुनर्नः पितरो मनो ददातु दैव्योजनः जीवम् व्रातगुं सचेमहि क्षम् पृथिवीमुतद्यायन्मातरम् विदरम् वाहेयम् शिव अग्निर्मातस्मादेन सोगार्हपत्यः प्रमुञ्चतु दुरितायानि च क्रमकरोतु मामनेन सम् प्रतिपोरुषमेकपालान्निर्मपत्येकमजलिक्तञ्जावन्तो गृह्यास्मस्तेभ्यः कमकरम् वसोनागुम् शर्मासि शर्म यजमानस्य शर्म मे दच्छैकदेव रुद्रो न द्वितीयायतस्थ आखुस्ते रुद्रवशुस्तञ्जुषस्वैषते रुद्रभागः सहस्वस्राम्बिकजातञ्जुषस्त्वभेषजङ्गवेश्वाजपुरुषादभेषजमसो अस्मभ्यम् भेषजगुम् सुभेषजर्यथा सति सुगमेषायमेष्याम्बरुद्रमधिमह्यमदेवन्त्यम्बकम् यथा नः श्रेयसः करद्यथा नो वस्य सः करद्यथा नः पशुमदः करद्यथा नो व्यवसायजात् त्यम्बकैर्यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् येष ते रुद्रभागस्तञ्जुषस्वते नापसेन परो मोजपतो देह्यवतधन्वापि नागास्तः कृद्दिवासाः ऐन्द्राग्नम् द्वादशकपालम् वैश्वदेवम् सरुमिन्द्राय सुनासीराय पुरोडासम् द्वादशकपालम् वायव्यम् पयः सौरुजमेककपालम् द्वादशकपगुंसेरम् दक्षिणाग्नेयमष्टाकपालम् निर्वपदि रौद्रङ्गावेशुकम् चरुमैन्द्रम् दधि वारुणैयममयम् चरुम् बहिनेधेनुर्दक्षिणाये देवाः पुरस्तदोऽग्निनेत्र दक्षिणसदो यमनेत्राः पश्चात्सदस्
सवितृणेत्रावुत्तरसदो वरुणनेत्रापरिषदो बृहस्पतिनेत्रारक्षोहणस्ते नः पान्तु तेनो बन्धुतेभ्यो नभस्तेभ्य स्वाहा समूढकुम् रक्षः सन्दग्धकुम् रक्षितमहकुम् रक्षोऽभिसन्दहाग्नजे रक्षोऽग्ने स्वाहायमाय सवित्रे वरुणाय बृहस्पतये दुवस्पदे रक्षोऽग्ने स्वाहाष्टिवाहीरथो दक्षिणा देवस्य त्वासवितुः प्रसवेश्विनो बाहुभ्याम् पूष्णास्ताभ्यागुम् रक्षसो मथञ्जुहोमि हतगुम् रक्षो मधिष्म रक्षो यद्वस्ते तद्दक्षिणा धात्रे पुरोणा संवादशकपालन्यर्वपत्यनुमत्यै चरुगुम् राकायै चरुगुम् सनीवार्यै चरुम् कुह्वै चरुम् विशनौ गावो दक्षिणाग्ना वैष्णवमेकादशकपालन्यर्वपत्ययैङ्गावैष्णवमेकादशकपालम् वैष्णवम् त्रिकपालम् वामनो वही दक्षिणाग्ने सौमीदमेकादशकपालम् नर्वपदेन्द्रा सौमीदमेकादशकपालकम् सौम्यम् चरुम् बभ्रदक्षिण ौष्णम् चरुम् नर्वपत्यैन्द्रापौष्णम् चरुम् पौष्णम् चरुभ्यश्यामो दक्षिणा वैश्वानरम् द्वादशकपालन्निर्वपति हिरण्यम् दक्षिणा वारुणैयममयम् चरुमश्वो दक्षिणा बारिहस्पत्यम् चरुन्निर्वपति ब्रह्मणो गृहेशिरपृष्ठो दक्षिणैन्द्रमेकादशकपालकम् राजन्यस्य गृहऋणभो दक्षिणादित्यम् चरुम् महिष्यै गृहे धेनुम् दक्षिणा वैररतम् चरुम् परिवृत्त्यै गृहे कृष्णानाम् गृहेणान्नखलभिन्नम् कृष्णा कूटा दक्षिणाज्ञेयमष्टाकपालकम् सेनान्यो गृहे हिरण्यम् दक्षिणा वारुणम् दशकपालकम् सूतस्य गृहे महान् दक्षिणा मारुदगम् सप्तकपालम् ब्राह्मण्यो गृहे दक्षिणा सावित्रम् द्वादशकपालम् शत्रुर्गृह उपध्वस्तो दक्षिणाश्विनम् द्विकपालकम् सङ्ग्रहे दुर्गृहे सपात्यौ दक्षिणामोष्णम् चरुम् भागदुःखस्य गृहे श्यामो दक्षिणा रौद्रङ्गावेभुगम् चरुमक्षाभावस्य गृहे शबल उद्वारो दक्षिणेन्द्राय सुत्राम्णे पुरोणा समेकादशकपालम् निर्वपतेन्द्रायागुम् होमुजेयम् नो राजा वृत्रः राजा भूत्वा वृत्रम् मध्यान्मयेत्रावारहस्पत्यम् भवति श्वेतारेः श्वेतवत्सादे दुग्धे स्वयम् मूर्ते स्वयम् असित आध्यास्वत्थे पात्रे चतुस्रक्तौ स्वयमवपन्नादे शाखादे कर्णाविश्च कर्णाविश्च तण्डुलाय विचिनुयाद्य कर्णाः सहयसि वारहस्पत्यो कर्णाः सहाज्य मयि प्रस्वयम् कृता मे दर्भवति स्वयम् दिनम् बर्हि स्वयम् कृतजिद्धस्यैव श्वेता श्वेतवत्सा दक्षिणा अग्नजय गृहपदजय पुरोडाशमष्टाकपालम् निर्वपदि कृष्णानाम् व्रेहेणागुम् सोमाय वनस्पदजे श्यामागम् चरुगुम् सवित्रे सत्यप्रसवाय पुरोडाशम् द्वादशकपालमाशूणाम् व्रेहेणागुम् रुद्राय पशुपदजे गावेधुकम् चरुम् बृहस्पदजे वाचस्पदजे नैवारम् चरुमिन्द्राय ज्येष्ठाय पुरोडाशमेकादशकपालम् महाव्रेहेणाम् मित्राय सत्याय याम्बाणाम् चरुम् वरुणाय धर्मपतये जपमयम् चरुगुम् सवितात्वा प्रसवानागुम् सुपदामग्निर्गृहपदे नागुम् सोमो वनस्पते नागुम् रुद्रः पशूनाम् बृहस्पतिर्वाचामिन्द्रो ज्येष्ठानाम् सत्यानाम् वरुणो धर्मपतीनाम् ये देवादे वसुभस्थत इमामुष्याय नमन मित्राय सुबद्धम् महते क्षत्राय महत आधिपत्याय महते जानराज्यादेशवो भरता राजा सोमोऽस्माकम् ब्राह्मणानागुम् राजा प्रदित्यन्नाम राज्यमधाति स्वाम् तनुपम् वरुणो अशुश्रेच्छुचे मित्रस्य व्रत्या अभोमामन्महि महदरदस्य नाम सर्वे व्राता वरुणस्याभो वन्विमित्रगे वैररातिमता रेतसोषुतम् दयज्ञजारिते नव्यत्रितो जरिमाणन्न आनद्विष्णोः क्रमासि विष्णोः क्रान्तमसि विष्णोर्विक्रान्तमसि
अर्थेतस्थापाम् पतिरसि वृषास्योर्मृषसेनोधिरक्षिरस्थ मरुतामोजस्थ सूर्यवर्चसस्थ सूर्यत्मजसस्थमान्दास्थवासाः विश्वभृतस्थ जनभृतस्थाग्नेस्तेजस्यास्थावामोषधे नागुं रसस्थापो देवेर्मधुमतेरगृह्णन्नोर्जस्वतीराजसूयाजचितानाः याभिर्मित्रावरुणापभ्यषञ्चनजाभिरङ्गमनयन्नत्यराजेः राष्ट्रदास्थ राष्ट्रम् दत्त स्वाहा राष्ट्रदास्थ राष्ट्रममुष्मै दत्त देवेनापः सम्मधुमतेर्मधुमतेभिसृज्य धर्महिमर्चः क्षत्रियायमन्वाना अनाधिष्टासि ततोर्जस्वतेर्महिमर्चः क्षत्रियाय दधतेरनिभृष्टमसि वाचो बन्धुस्तपोजाः सोमस्य धात्रमसि शुक्रावः शुक्रेणोत्पुनामि चन्द्राश्चन्द्रेणामृता अमृतेन स्वाहा राजसूयाजमिदानाः सधमादोद्युम्यनेरोर्जयेतापस्युपोपसानः अस्याशुचक्रे वरुणस्रथस्थमपागुं शिशुर्मातृतमाः सन्तः क्षत्रस्योर्ममसि क्षत्रस्य यो निरस्याभिन्नो अग्निर्गृहपतिराभिन्नजिन्द्रोभिद्धस्रभाविन्नः पूषा विश्ववेदा आभिन्नौ मित्रा वरुणापिता वृथावाभिन्नेद्यावापृथिवीकृतव्रते आभिन्ना देव्यलितिर्विश्वयोद्याभिन्नो यमसा वामुष्यायणोऽस्यां विश्वस्मिन् राष्ट्रे महते क्षत्राय महत आधिपत्याय महते जानराज्य ोऽस्माकम् ब्राह्मणानागुम् राजेन्द्रस्य वज्रो शिवार्द्रग्धस्पजाजम् रक्तम् मध्याच्छत्रुपाधनास्थपादमाः प्रत्यञ्चम् पादमातिर्व्यञ्चमन्वञ्चम् मा पाददिग्भ्यो मा पाद विश्वाभ्यो मा नाष्ट्राभ्यः पादहिरण्यवर्णाम्यलोकेजस्थोणावृदितौ सूर्यस्यारोहतम् वरुणमित्रगर्तम् ततश्च क्षाथामदितिन्दितिम् च समिधमादिष्ठगायत्रे त्वा छन्दसामवदत्रिवृत्स्तोमोरसन्तरगोसामान्यर्देवताम् ब्रह्म द्रविणमुग्रामादिष्ठत्तिष्ठुत्वा छन्दसामवद पञ्चदशस्तोमो बृहत्सामेन्द्रो देवताः क्षप्रम् द्रविणम् विराजमादिष्ठ जगते त्वा छन्दसामवद सप्तदशस्तोमो वैरूपगुम् सामवदतो देवता विद्रविणमुदेचैमादिष्ठानुष्टुत्वा छन्दसामवत्वे कविगुंसस्तोमो वैराजगुंसामित्रावरुणौ देवता बलन्द्रविणमोर्ध्वामादिष्ठान्यस्त्वा छन्दसामवदोत्तृणवत्रयस्त्रिगुंसौ स्तोमौ शाग्वरदैवते सामने बृहस्पतिर्देवता वर्चो द्रविणमेदृञ्चान्यादृञ्चैतादृञ्च प्रतिदृञ्च मितश्च संमितश्च सफराः शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिष्माग्निश्च सत्यश्च तपाश्चात्यगुम्भाः अग्नरे स्वाहा सोमाय स्वाहा सवित्रे स्वाहा सरस्वत्ये स्वाहा भूष्णे स्वाहा बृहस्पतये स्वाहेन्द्राय स्वाहा घोषाय स्वाहा श्लोकाय स्वाहा गुंसाय स्वाहा भगाय स्वाहा क्षेत्रस्य पतये स्वाहा पृथिव्ये स्वाहा अन्तरिक्षाय स्वाहा दिवे स्वाहा सूर्याय स्वाहा चन्द्रमसे स्वाहा नक्षत्रेभ्य स्वाहाभ्य स्वाहा औषधेभ्य स्वाहा वनस्पतिभ्य स्वाहा चराचरेभ्य स्वाहा परिप्लवेभ्य स्वाहा सरे सृपेभ्य स्वाहा सोमस्य त्विषदसि तपे ममे त्विषद्भोजादमृतमसि मृत्योर्मा पाहि विद्योन्मा बाह्यवेष्टादम् दशोका निरस्तन्नमुचे शिरः सोमो राजा वरुणो देवा धर्मशुभश्च ये ते ते वाचकौ सुमन्तान्ते ते प्राणकौ सुमन्तान्ते ते चक्षुः सुमन्तान्ते ते श्रोत्रगुं सुमन्तागुं सोमस्य त्वाद्युम्नेनाभिरञ्जाम्यग्नेस्तेजसा सूर्यस्य वर्चसेन्द्रस्येन्द्रियेण मित्रावरुणजोर्वीर्येण मरुदामोदसा क्षत्राणाः क्षत्रपतिरस्य दिवस्वाहि समापवृत्रन्नधरागुदेचेरहिं बुद्धजमनुसञ्चरन्ते स्ताः पर्वतस्य मृगभस्य पृष्ठेनावश्चरन्ति स्वसितयानाः
रुद्रयत्ते कृते वरुन्नाम तस्मै हुतमसि यमेष्टमसि प्रजापतेन त्वदे दान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु भजग्स्याभवदजोरदीनाम् इन्द्रस्य वज्रो शिवार्द्रघस्तजाजम् रुद्रम् बद्धान्नित्यावरुणयोस्त्वा प्रशास्त्रो प्रशिषानुनज्ञयज्ञस्य योगेन विष्णाक्रमसि विष्णोक्रान्तमसि विष्णोर्विक्रान्तमसि मरुताम् प्रसवेजेशमाब्दम् मनस्तमहमिन्द्रजेण वीर्येण पशूनाम् मञ्जुलसुतपेपमे मन्युर्भोजान्नमो मात्रे पृथिविजे माहम् मातरम् पृथिवेगम् हिगम् ृथिवेहिकम् चेदयदस्याजुनस्याजुर्मेधेह्योऽर्घस्योऽर्घम् मेधेहिजुङ्गसि वर्चो शिवर्चो मयुधे अग्नजे गृहपतये स्वाहा सोमागमनस्पतये स्वाहेन्द्रस्य बलाजस्वाहा मरुतामोदसे स्वाहा पुंसस्सु जिषद्वसुरम् ददिक्षसद्धोदा मे दिषदधिक्षर्दुरोणसत् ऋषद्वरसदृतसद्व्योमसदब्जा गोजारिदजा अद्रिजारितम् बृहत् निप्रासि वरुणोऽसि समहम् विश्वैर्देवैः क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसि स्यो नामासेत शशतामासेत माद्वाहिगुंसेन्मामाहिगुंसेन्निषसादधृतम् क्रतो वरुणः पस्त्या स्वासाम् आज्यागसुक्रतुर्ब्रह्म वगम् राजन् ब्रह्मासि सवितासि सत्यसवो ब्रह्मा त्वगम् राजन् ब्रह्मासेन्द्रोऽसि सत्यौजा ब्रह्मा त्वगम् राजन् ब्रह्मासि मित्रोऽसि सुषेवो ब्रह्मा त्वगम् राजन् ब्रह्मासि वरुणोऽसि सत्यधर्मे स वज्रोऽसि वार्त्रघस्तेन मेरध्यदिशोऽभ्यजगम् राजा भोस्वशोका सुमङ्गला।